रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नायनः चतुर्थः पाठः विद्यालयः एषः विद्यालयः अत्र छात्राः शिक्षकाः शिक्षिकाः च सन्ति एषा संगणकयंत्र प्रयोगशाला अस्ति एतानि संगणकयंत्राणि सन्ति एतत् अस्माकं विद्यालयस्य उद्यानम् अस्ति उद्याने पुष्पाणि सन्ति वयम् अत्र क्रीडामः पठामः च रीचा तव नाम किम् प्रणवः मम नाम प्रणवः तव नाम किम् रीचा मम नाम रीचा त्वं कुत्र पठसि प्रणवः अहम् अत्र एव पठामि रीचा अहम् अपि अत्र एव पठामि इदानीम् आवाम मित्रे स्वः शिक्षिका छात्राः यूयं किं कुरुथ छात्राः आचार्ये वयं गच्छामः यूयं कुत्र गच्छथ वयं सभागारं गच्छामः युष्माकं पुस्तकानि कुत्र सन्ति अस्माकं पुस्तकानि अत्र सन्ति शिक्षकः छात्रौ युवां किं कुरुथः छात्रौ आचार्य आवां श्लोकं गायावः शिक्षकः शोभनं किं युवां श्लोकं न लिखतः आवां लिखावः पठावः गायावः चित्राणि अपि रचयावः शिक्षकः बहु शोभनम् शब्दार्थः संगणकयंत्राणि अनेक कंप्यूटर अस्माकं हमारा हम लोगों का वयम हम सब तव तेरा मम मेरा त्वं तुम अहम मैं एव ही अपि भी इदानीं अब इस समय आवाम हम दोनों मित्रे दो मित्र स्वः हम दोनों हैं यूयम सर्वनाम तुम सब आचार्ये शिक्षिका संबोधन युष्माकं तुम्हारा तुम लोगों का कुत्र कहां सभागारम सभागार को युवाम तुम दोनों आचार्य गुरु शिक्षक संबोधन शोभनम अच्छा गायावह गाते हैं गाती हैं रचयावह बनाते हैं बनाती हैं अभ्यासः उच्चारणं कुरुतो अहम् आवाम वयम् माम आवाम अस्मान् मम आवयोः अस्माकं त्वं युवाम यूयम् त्वाम युवाम युष्मान् तव युवयोः युष्माकं